Namaskaram, I am Niranjan Matrishwa and I am here to chant Swasti Suktam. Om Harihi Om Shri Gurubhyo Namaha Harihi Om Atha Swasti Suktam Swasti no Mimeta Bhaga Swasti Devyaditira Narvanaha स्वस्ति पूषा असुरो दधातु न स्वस्ति ध्यावा पृथिवीषु चेतुना स्वस्तये वायुमुपभ्रवामहै सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वागणं स्वस्तये स्वस्तया आदित्यासो भवन्तु नः विश्वे देवानो अध्या स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये देवा आवन्तृभव स्वस्तये स्वस्ति नो रुद्रः पात्वं हासः स्वस्ति मित्रावरुणा स्वस्ति पथ्ये रेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदिते कृधि स्वस्ति पन्थामनुचरे वसूर्या चन्द्रमसा विवा पुनर्ददताज्ञाथा जानता संगमे महि स्वस्त्ययानन्तार्क्ष्यमरिष्ठनेमिं महद्भूतं वायसन् देवतानाम् असुरग्नमिन्द्रासखं समत्सु बृहद्यशो नावामि वारुहेम अंहोमुचामाङ्गिरा सङ्गयन् च स्वस्त्यात्रेयं मनसा च तार्क्ष्यम् प्रयातपाणिः शरणं प्रपद्ये स्वस्ति संवादेष्वभायन्नो अस्तु स्वस्ति न इन्द्रो वृद्धश्रावा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्ददातु हरिः ओम्।